હવે વિનંતી કરીશ ધોરણ 8 ની બહેન સાક્ષીને કે તેઓ આપણને પોતાની સ્પીચ આપે મહાત્મા ગાંધી ઉપર, જે સંસ્કૃતમાં એ લઈને આવી રહી છે। આપણે સૌ સાક્ષીને વધાવશું। महात्मा गांधी विषये किंचित वदामि। महात्मा गांधी महोदय अस्मात् भारतमातु सुपुत्र आसीत्। तस्य पूर्णनाम मोहनदास करमचंद गांधी इति अस्ति। जनार्दन स्नेहे बापू इति कथयन्ति। गांधी महोदयस्य जन्म 68 वर्ष अक्टोबर मासस्य द्वितीय दिनांके गुजरात राज्यस्य पोरबंदर नगरे अभवत्। तस्य पितुः नाम करमचंद गांधी अने मातुः नाम पुतलीबाई आसीत्। स सत्यस्य अहिंसाय च उपासक आसीत्। स अकथयत् सत्याग्रह परमो धर्मः। तस्य नेतृत्वे भारत देश आंग्लेभ्यः स्वतंत्रता मिळतात। गांधीजी सरल जीवन उच्च विचार इति सिद्धांत विश्वसिति स्म। वयं तत् सदैव स्मरामः। जयतु संस्कृतं जयतु भारतम्। अस्तु।